नमस्ते। अधुना पुरोहितः उवाच इति लघुनाटकं श्राव्यरूपेण शृणुमः। पात्राणि: पुरोहितः, अधिकारी। स्थानं: पुरोहितस्य गृहम्, अधिकारेः कार्यालयं। समयः: प्रभातवेला। हरि ओम। कार्यालये अधिकारी। हरि ओम। अहं पुरोहितः नारायणाचार्यः वदामि। कः? पुरोहितः वा? आम्, अहं पुरोहितः वदामि। कः विशेषः? अहं गिरिनगरे वासं करोमि। मम गृहस्य पुरतः एकः गर्दभः पतितः अस्ति। हा? गर्दभः वा? तं दण्डेन ताडयतु भोः, सः उत्थाय गच्छति। सः गर्दभः मृतः अस्ति भोः। शीघ्रं शवं निष्कासयितुं व्यवस्थां कुर्वन्तु। मृतः वा? भवतु भो महाशय, भवान् पुरोहितः किल? आम्, अहं पुरोहितः नारायणाचार्यः। उपहासपूर्वकं। भोः, स्वयं पुरोहितः किल भवान्? तर्हि भवान् एव अग्रिमं संस्कारं कारयतु। तदर्थं किमर्थं दूरवाणीं कृतवान्? विचिन्त्य: हो, शवसंस्कारं तु अहमेव करोमि भोः, तदर्थं दूरवाणीं न कृतवान्। तर्हि किमर्थं दूरवाणीं कृतवान्? उपहासरूपेण। यथा कोऽपि मृतः भवति तथा बान्धवेभ्यः वार्तां सूचयन्ति किल, अतः भवते दूरवाणीं कृतवान्।